गजाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वरपादपङ्कजं। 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 गजाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकं
नमामि विघ्नेश्वरपादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् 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 नमामि विघ्नेश्वरपादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम्
नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् दशाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं
उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वरपादपङ्कजं गजाननं भूतगणादिसेवितं कविदजम्बोफलचारुभक्षणम् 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 उमासुतं शोकविनाशकारिकं
नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वर पादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम्
चारुभक्षणम् उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम् गजाननं भूतगणादिसेवितं कविदजम्बो फलचारुभक्षणम् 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 उमासुतं शोकविनाशकारिकम् नमामि विघ्नेश्वरपादपङ्कजम्
पङ्कजं गजाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वरपादपङ्कजं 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 गजाननं भूतगणादिसेवितं कविदजाम्बो फलचारुभक्षणम् उमासुतं शोकविनाशकारिकं नमामि विघ्नेश्वरपादपङ्कजम्